Suprabhatam. Let us chant Bhagavad Gita. Arjuna Uvacha. Again. Sthita prajnasya ka bhasha. Samadhistasya Keshava. Sthita prajnasya ka bhasha. Samadhistasya Keshava. स्थितधीः किं प्रभाषेत किमासीत व्रजेत किम् स्थितधीः किं प्रभाषेत किमासीत व्रजेत किम् In the first line, it is samadhisthasya. I had made a mistake. Samadhisthasya is what I had chanted. Samadhisthasya is the correct one. Once we'll chant that phrase itself. Samadhisthasya Keshava. Again. Very good. Now the entire shloka together twice. Sthita prajnasya ka bhasha. Samadhisthasya Keshava. Sthita hi kim prabhasheta. किमासीत व्रजेत किम् स्थितप्रज्ञस्य का भाषा समाधिस्थस्य केशव स्थितधि किं प्रभाषेत किमासीत व्रजेत किम्. We request Acharya ji to kindly explain. अत्र अस्मिन् श्लोके पदद्वयं विद्यते. भाषा प्रभाषा इति पदं. भाषा प्रभाषा. संस्कृतं नाम सम्यक् कृतं संस्कृतं. सम्यक् उत्तमतया संस्कार आनयनेन आधानेन यत् सम्यक् क्रियते तस्य संस्कारः इति नामधेयम्. अत्र संस्कृतभाषया सरलसंस्कृतभाषया अस्य श्लोकस्य विवरणं दातुं प्रयत्नः क्रियते. संस्कृतं सर्वेषाम् अत्र उपविष्टानां भाषा. केवलं भाषा न, अस्माकं प्रभाषा. केवलं प्रभाषा न, अस्माकं विभाषा. न केवलं विभाषा, अस्माकम् अतिभाषा. न केवलम् अतिभाषा, अस्माकं परिभाषा. गंभीरः विचारः सम्यक् ज्ञातव्यः. भाषा इत्युक्तौ संवादार्थं परस्परं व्यवहारार्थं यदा उपयुज्यते भाषा. अतः अत्र प्रकृते स्थितप्रज्ञः समाधिस्थः सः किं भाषते
सः स्थितप्रज्ञः कथं प्रभाषते, कथम् उपविशति, कथं गच्छति सञ्चरति इति अर्जुनः कृष्णं पृच्छति। अस्माकं मनसि संस्कृतं कठिनम् इति भ्रमः न स्यात्। अत्र ये उपविष्टाः अस्माकं भाषा कदाचित् भाषा भिन्ना, केषाञ्चन कासाञ्चन मराठी, केश्च विदेशतः आगताः, कासाञ्चन केषाञ्चन फ्रान्स्, जर्मनी, इटली, इंग्लिश् इत्यादि भाषाः भवन्ति। किन्तु ये च मानवाः, सर्वे मानवाः, ते मंगोलियन मानवाः स्युः, आफ्रिकन मानवाः स्युः, इंग्लिश मानवाः, ऑस्ट्रेलियन मानवाः, अरेबिक मानवाः, भारतीय मानवाः, पाकिस्तान मानवाः, सर्वेषां मानवानां येषां यासां शरीरम् एवं भवति, वर्टिकल भवति, हारिजान्टल न भवति, इत्थं मानव शरीरं धृत्वा ये मानवाः भूमौ सन्ति, भूमिम् आगताः, सर्वेषां प्रभाषा विभाषा अतिभाषा परिभाषा संस्कृतमेव संस्कृतमेव संस्कृतमेव। अतः संस्कृतं नाम सकलमानवानां मातृभाषा। कन्नडजनानां कन्नडं मातृभाषा, तमिळ्जनानां तमिळ्भाषा कन्नड मातृभाषा। किन्तु मानवमात्रस्य ये मानवदेहधारिणः तेषां भाषा संस्कृतम्। अतः अत्र वयं योगं पठामः, योगस्य भाषा संस्कृतं। प्रकृतिचिकित्साशास्त्रं पठामः, तस्य शास्त्रस्य भाषा संस्कृतम्। वयं शास्त्रं पठामः, वेदं पठामः, योगं पठामः, चिकित्सां पठामः, सर्वेषां शास्त्राणां मूलग्रन्थाः संस्कृतभाषायामेव सन्ति। तदेव अध्येतव्यं। तदानीं यथार्थतया केवलं भाषा न प्रभाषा का इति ज्ञायते। अतः पृच्छति पार्थः, भाषा का? ये योगिनः सन्ति तेषां भाषा का? भाषा इत्यस्य कोऽर्थः आङ्ग्लभाषायाम् अत्र लिखितमस्ति। किमस्ति? डिस्क्रिप्शन किम, नरेशन किम। इदानीं नेरेटिव इति वदन्ति जनाः। अर्थात् प्राथमिकरूपेण केन शब्देन तस्य परिचयः क्रियते। उदाहरणार्थं योगविषये कथं योगः इति शब्दम् उच्चारयामः, केषाञ्चन योगो नाम कः इति ज्ञायते। चिकित्सा इत्युक्तौ चिकित्सा, भारतीय चिकित्सा आयुर्विज्ञानं योगविज्ञानम् इति ज्ञायते। प्राथमिकपरिचयः यदा उच्यते सा भाषा। स्थितधि किं प्रभाषेत इति द्वितीयः प्रश्नः। प्रभाषेत इत्यस्य कोऽर्थः? प्रभाषा नाम मूलग्रन्थेन यस्य परिचयः क्रियते प्रभाषा भवति। हनुमान् वेदविद आसीत्, व्याकरणशास्त्रं ज्ञातवान् इति रामः वदति। पंपातीरम् आगच्छति रामः लक्ष्मणः द्वौ। उपरि पर्वतस्य उपरि सुग्रीवः भवति। द्वौ रामः लक्ष्मणौ विचित्रवेषधारिणौ, धनुर्धरौ, किन्तु जटावल्कलधारिणौ। अतः सुग्रीवस्य मनसि भीतिः संशयः। सः हनुमन्तं वदति, गच्छ, तौ द्वौ मायाविनौ वा
अस्माकं शत्रवः वा मित्राणि वा के एषः हनुमान् आगच्छति वटुवेषं धृत्वा बालकवेषेण आगच्छति आगत्य सम्भाषणं करोति रामेण लक्ष्मणेन सह तदानीं रामः वदति तत्र संस्कृतं नाम किम् इति वाल्मीकेः आशयः वर्तते रामः तस्य संस्कृतभाषां श्रुत्वा वदति एषः वटुः न केवलं भाषते प्रभाषते इति वदति रामः किमर्थं प्रभाषते यतोहि एषः ऋग्वेदं यजुर्वेदं सामवेदं वेदम् अधीतवान् अतः सर्वत्र स्पष्टता अस्ति कुत्रचिदपि अक्षरे एकोऽपि दोषो नास्ति तथा भाषते अयं वटुः इति बहु सन्तुष्टः रामः लक्ष्मणं वदति पश्यतु एतस्य संस्कृतं शृणोतु इति वदति यतोहि न केवलं भाषायां दोषाः भवन्ति ओगुत्ताने ओयितवने इत्यपि भवति मण्ड्य डिस्ट्रिक्ट् मध्ये कन्नडभाषा किन्तु सापि भाषा एव उत्तरकर्नाटके एल् ಹೊಂಟಾನ एल् ಬಂದಾನ ಯಾಕೆ ಬಂದಾನ एतदपि कन्नडभाषा एव किन्तु प्रभाषास्वरूपम् एवं न भवति शुद्धं भवति मूलग्रन्थ अध्ययनेन भाषा परिशुद्धा भवति प्रभाषा व्याकरणं सम्यक् अधीत्य भाषते एकोऽपि अपशब्दो न भवति अपशब्दः न निर्गच्छति मुखात् तथा भाषते अयं बालः हनुमान् इत्यपि न जानाति यतः वटुः इति वदति अतः विभाषा हनुमान् प्रभाषते हनुमान् विभाषते अतः भाषा भिन्ना प्रभाषा भिन्ना अत्र तथा प्रथमन्तु समाधिस्थः प्रज्ञः कथं भाषते द्वितीयस्तरे कथं प्रभाषते ततः परं प्रश्नद्वयं कथम् उपविशति योगासन अभ्यासिनः कथम् उपविशन्ति तथैव कथं कायशिरोग्रीवं धारयन् अचलं स्थिरः भगवद्गीतायां वयं पठामः समस्थितिः तथा इति उत्तरं वदति ततः परं व्रजति कथं व्रजति यथा चलति सम्यक् पूर्णपादं भूमौ विन्यस्य सञ्चरेत् तदानीं तस्य स्थितिः समीचीना भवति उरसि समता शिरसि समता ग्रीवायां समता एवं समता भवेत् सञ्चारकाले अतः एतादृशविषये अर्जुनः प्रश्नं पृच्छति अर्थात् योगी कथं वदेत् कथं चरेत् कथं चलेत् कथं पठेत् इत्यादिकं सर्वं नानाप्रश्नाः एकत्रैव सङ्कलिताः उत्तरं ब्रवीति इतः परं कृष्णः अर्थात् भगवान् उवाच अग्रे उत्तरं प्रश्नस्य अर्थः अद्य सम्यक् सरलरूपेण ज्ञातः इति अहं भावयामि प्रथमं तु मनसि भ्रमः न स्यात् संस्कृतम् अस्माकं न संस्कृतमेव अस्माकं प्रभाषा विभाषा परिभाषा अतिभाषा अग्रे वक्ष्यामि महान् गम्भीरः विषयः सरलरूपेण ज्ञातव्यं भवति ओम स्वस्ति।